अथ श्रीपुरुषोत्तमाष्टकम्। दिव्यभूषणहेमनिरमित भूषितं तुलसीप्रियं ताहियाधरराजशेखर राजपूजितसुन्दरम्। विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभम्। प्रेममिश्रितवारिशीतलचन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। दारुदैवत सर्वसुन्दर वेषकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभम्। रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं। शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षकदुष्टनाशक शिष्टपालनकारितं। क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं। कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभम्। नन्दिघोषविहारकारण पार्थसारथिभाषिनं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवम्। हे रमावरकृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। दिव्यभूषणहेमनिरमित भूषितं तुलसीप्रियं ताहियाधरराजशेखर राजपूजितसुन्दरम्। विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। गुण्डिचामखधारकं। जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिनं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं हे रमावर कृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं ताहियाधरराजशेखर राजपूजितसुन्दरं विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारितकौशलं श्रीमहाप्रभुरूपमोहक। इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षकदुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं हे रमावर कृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर। जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं। क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं। कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं। नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं। हे रमावरकृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं। विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं। प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दारुदैवत सर्वसुन्दर वेषकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं। रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं। शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं। क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं हे रमावरकृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दारुदैवत सर्वसुन्दर वेषकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षकदुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभम्। नन्दिघोषविहारकारण पार्थसारथिभाषिनं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवम्। हे रमावर कृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरम्। विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभम्। प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। दारुदैवत सर्वसुन्दर वेषकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभम्। रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं। शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं। क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं। कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभम्। नन्दिघोषविहारकारण पार्थसारथिभाषिनं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवम्। हे रमावर कृष्णनागर। जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दिव्यभूषणहेमनिर्मितभूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं। विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं। प्रेममिश्रितवारिशीतलचन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दारुदैवत सर्वसुन्दर वेषकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं। रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं। शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षकदुष्टनाशक शिष्टपालनकारितं। क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं। कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं। नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं। हे रमावर कृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दिव्यभूषणहेमनिर्मितभूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं। विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं। वरदायकं परमेश्वरं गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिनं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं हे रमावर कृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर। वेशकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षकदुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं हे रमावरकृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दिव्यभूषणहेमनिर्मित भूषितं तुलसीप्रियं टाहियाधरराजशेखर राजपूजितसुन्दरं विश्ववन्दितचक्रधारक घोषकारकवैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वतनीलमाधव भक्ततारणदुर्लभं प्रेममिश्रितवारिशीतल चन्दनायितकेशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारितकौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डपपूज्यपूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादकगोपनायक क्षीरसागरशायिनं माधवं मधुसूदनं भज। लक्ष्मणाग्रजधन्विनं शान्तिदायकबुद्धभास्वर जैनजीवनरक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। भोगकारक अन्नखादक दिव्यजीवनयापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजितनेत्रमोहक नीरजाननमञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। नीलसागरतीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारणकार्यघोषित भेदबोधितभक्तिदं कूटवञ्चकचञ्चलाश्रित हारमण्डितकौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। पापपङ्किललोकदण्डित नन्दतारकचञ्चलं दासभाजनशोकनाशन खेदभेदनसौष्ठवं हे रमावरकृष्णनागर जानकीचरनिर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। इति श्रीपुरुषोत्तमाष्टकं सम्पूर्णम्।